अथ बस्तिकर्कः ब्लैडर कैंसर स्वरूपम् मूत्र संग्रहणो देशः श्रोणिस्थ कोष्ठ सन्निभः अनेकावृत्ति संवेष्टो बस्तिर्मूत्राशयोथवा बस्तिकर्काख्य रोगोयम् पुंस्वधिकं यदेधता अन्तस्तमकलाकोशी गतानयम्यतो भवेत् बस्तिकर्के कफो मुख्य स्त्रिदोषजे गदे भवेत् मेदोस्रमांसधातूनां दुष्टिरत्र विशेषतः कफेन सह मेदोस्र मांसधातुज संग्रहः बस्ति देशे प्रजायेत बस्तिकर्कस्ततो भवेत् निदानम् अविज्ञातः समीचीनो हेतुस्तु बस्तिकर्ककृत् तथापि धूमपानाद्वौद्योगिकरङ्गसङ्गतः औषधसेवनाच्चापि सङ्क्रमात् परजीविनः वैकिरणाच्च सम्पर्कात् बस्तिकर्को गदो भवेत् लक्षणम् श्रोणौ वृद्धिस्तथा पीडा भूयो मूत्रात्वसङ्क्रमः रक्ताल्पता च मूत्रस्य त्यागे व्यथाशु वृत्तिता बस्तिकर्कातिवृद्धौ च क्षुण्णाशः परिवृक्कतः चास्नः शूलं च भारौण्यं पाण्डुः शोथश्च पादयोः इति बस्तिकर्कः